इदानीं पश्यन्तु दाडिमम् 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 अस्ति सर्वे वदन्तु दाडिमम् अस्ति दाडिमं नास्ति दाडिमम् अस्ति दाडिमं नास्ति गोलिकास्त्रम् गोलिकास्त्रम् अस्ति बहु समीचीनं कुञ्चिका अस्ति कुञ्चिका नास्ति इदानीं वदन्तु दर्वी दर्वी अस्ति बहु समीचीनम् अस्तु अस्तु गोलिकास्त्रम् अस्ति गोलिका नास्ति गोलिकास्त्रम् अस्ति गोलिका नास्ति चषकः चषकः अस्ति किं नास्ति जलं नास्ति अथवा कापीपानं नास्ति कापीपानं कुत्र अस्ति कापीपानम् उदरे अस्ति मम उदरे अस्ति कापीपानम् उदरे अस्ति कापीपानं नास्ति अस्तु दर्वी दर्वी अस्ति वा क्वथितं साम्बार् क्वथितं अस्तु सर्वे वदन्तु चषकः अस्ति किं नास्ति चायं नास्ति सम्यक् अपि च पानकं नास्ति सम्यक् उत्तमं पानकं नास्ति नारिकेलरसं नास्ति नारिकेलजलं नास्ति फलरसं नास्ति सम्यक् इदानीमेव सम्यक् दुग्धं नास्ति पश्यतु सर्वेषां मस्तके किं किम् अस्ति इदानीमेव बहिः आगच्छति दुग्धं नास्ति फलरसं नास्ति पानकं नास्ति अय्यो बुभुक्षा अस्ति उत्तमम् अस्तु इदानीं गोलिका अस्ति किं नास्ति गोलिकास्त्रम् अस्ति गोलिका नास्ति कोशः पश्यतु कोशः कोशः धनं नास्ति कोशः अस्ति धनं नास्ति धनं नास्ति मस्तकं वदन्तु मस्तकं सर्वे वदन्तु मस्तकं बुद्धिः नास्ति बुद्धिः नास्ति वा अट्ली किञ्चित् अस्ति किञ्चित् लघु किञ्चित् अस्ति किञ्चित् अस्ति इति वद उत्तमं सम्यक् धन्यवादः किञ्चित् अस्ति वेणी नास्ति सम्यक् वेणी नास्ति सर्वे स्मरन्ति वा केशः सर्वे वदन्तु केशः लावण्या भगिन्याः वेणी पद्मजा भगिन्याः वेणी पद्मावती भगिन्याः वेणी शिल्पश्री भगिन्याः वेणी मम केशः श्रीहरिमहोदयस्य केशः उमेश महोदयस्य केशः चन्द्रशेखर महोदयस्य केशः देवीप्रसाद महोदयस्य केशः चैत्रा भगिन्याः वेणी कम्मी भगिन्याः वेणी शिल्पश्री भगिन्याः वेणी वेद मनोज महोदयस्य
केशः वा वेणि वा केश नास्तु सम्यक् श्वेतकेशः सम्यक् श्वेतकेशः तद् एतदपि उपयोगं करोतु सुन्दरश्वेतकेशः वदन्तु तावदेव संस्कृतम् एषः महाकवि कालिदासः वाल्मीकि महर्षिः ते सर्वे समस्तपदम् उपयोगं कुर्वन्ति लाङ्ग् वर्ड् समस्तपदं तद् किम् एतदेव केशः श्वेतकेशः सुन्दरश्वेतकेशः महोजः सुन्दरकेशः तावदेव समस्तपदम् इति अस्ति बहु सिम्पल् अस्ति सिम्पल् वा न वा आम् न तर्हि सर्वे वदन्तु संस्कृतं सरलम् बहु समीचीनम् अस्माकं जीवने अहं संस्कृतं पठितुम् इच्छामि आशा अस्ति आम् न परन्तु जीवने किं प्राब्लं भवति अहं वदामि सर्वे शृण्वन्तु किं प्राब्लं भवति समस्याद्वयं भवति प्रथमसमस्या अहं न जानामि इति भवति अहं संस्कृतं वक्तुम् इच्छामि न जानामि सत्यं प्रथमसमस्या फस्ट् द्वितीयसमस्या समयः नास्ति इति द्वितीयसमस्या समयः नास्ति आम न वा सर्वे वदामः वा अस्तु अत्र तदेव अस्माकं भारतीयसंस्कृतेः वैशिष्ट्यमस्ति अस्माकं कार्यं किम् अस्माकं कार्यं कथं पठामि तद् अस्माकं कार्यं नास्ति समयम् आनयनम् अस्माकं कार्यं नास्ति योर् जाब् इस् नाट् कथं हौ हेगे अस्माकं कार्यं नास्ति अस्माकं कार्यं किम् अस्माकं कार्यं सङ्कल्पः तावदेव अस्माकं कार्यं दट्स् इट् सङ्कल्पम् इत्युक्ते किम् आरम्भे वयं श्लोके किम् उक्तवन्तः पठामि संस्कृतं नित्यं सः एव सङ्कल्पः कथं सङ्कल्पः श्रद्धया सङ्कल्पः भक्त्या सङ्कल्पः अहं सङ्कल्पं करोमि श्रद्धया सङ्कल्पं करोमि भक्त्या सङ्कल्पं करोमि देवः आगत्य कथम् इति वदति हेगे इति वदति देवः आगत्य समयं ददाति मम कार्यं न मम कार्यं किं केवलं सङ्कल्प अहं संस्कृतं पठामि तावदेव दट्स् इट् तावदेव उत्तमं सम्यक् भवन्तः सर्वे निपुणाः यु हैव् आल् डिसैडेड् अहं संस्कृतं पठामि इति तर्हि निश्चयेन संस्कृतेन सम्भाषणं ग्यारण्टीड् अस्ति परन्तु प्रतिदिनं करणीयम् अहं संस्कृतं पठामि इति प्रतिदिनम् एकवारं वा न्यूनातिन्यूनं वा पठामि संस्कृतं नित्यम् इति सङ्कल्पं करणीयं तर्हि देवः आगत्य अस्मान् बोधयति सम्यक् आम् न सर्वे एकवारं वदन्तु पठामि संस्कृतं अस्तु fill in the blanks मा कुर्वन्तु सम्पूर्णवाक्यं वदतु नित्यम् उत्तमं पश्यतु सर्वे तावत् संस्कृतं वदन्ति उत्तमाः पण्डिताः इति अस्तु सर्वे वदन्तु अस्ति नास्ति अभिनयं कुर्वन्तु अस्ति नास्ति उत्तमम्